श्रीगुरुभ्यो नमः श्रीशिवपञ्चाक्षरनक्षत्रमालास्तोत्रं प्रीमदात्मने गुणैक सिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नामशेषितानमद्भवान्धवे नमः शिवाय प्रधानबन्धवे नमः शिवाय कालभीतविप्रबालपालते नमः शिवाय शूलभिन्नदुष्टदक्ष फालते नमः शिवाय मूलकारणाय कालकालते नमः शिवाय पालयाधुना दयालवालते नमः शिवाय इष्टवस्तु मुख्यदानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारिदिव्यसिन्धुमस्तते नमः शिवाय पापदारिणे नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय व्योमकेशदिव्यभव्यरूपते नमः शिवाय हेममेदिनीधरेन्द्रचापते नमः शिवाय नाममात्रदग्धसर्वपापते नमः शिवाय कामनैकता हृद्दुरापते नमः शिवाय ब्रह्ममस्तकावलिनिबद्धते नमः शिवाय जिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय जिह्मकालदेहदत्तपद्धते नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजायमानशर्मणे नमः शिवाय हेमकान्तिचाकचक्यवर्मणे नमः शिवाय सामजासुराङ्गलब्धचर्मणे नमः शिवाय जन्ममृत्युघोरदुःखहारिणे नमः शिवाय चिन्मयैकरूपदेहधारिणे नमः शिवाय मन्मनोरथावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय यक्षराजबन्धवेदयालवे नमः शिवाय दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय पक्षिराजवाहहृच्छयालवे नमः शिवाय अक्षिफालवेद पूततालवे नमः शिवाय